करचरणकृतम्ब कायजं कर्मजं श्रवणनयनजं मानसं वापराधं वेदं वेदं सर्वमेतच्छमस्व जय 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 करुणाब्धे श्री महादेव शंभो हरे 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 करुणाब्धे श्री महादेव शंभो ओम वंदे देव तत्राक्षर सहस्रपाद सभूमिगुं सरतस्वा अतिशद्यसाङ्गुलं पुरुष एवेदगुं सर्वञ्जद्भूतन् च वाव्यं उदानतत्सेसानो जदन्नेन निरोक्षन् पुरुषं जातपगतः तेन देव अयजन्तसाध्यानि नयच्छति यत्पुरुषं वदतु अतिदाव्यकल्पयन्नामुखं किं स्यासीत् किं बाहो किमूरुपाद उचित्ते ब्राह्मणो समुखमासीत् बाहो राजन्नः यतः ऊरो तस्य द्वैषः चन्द्रमानसो जातक्षोः सूर्यो अजायत रुद्राक्षप्रामिष्टमुखादिजायत राज्याभासि अन्तरिक्षं कृष्णोद्योः समर्थतज्ञाभूष श्रोत्रार्था लोकान् अकल्पयन्नयपुरुषेण अविखादेव सांगृतदाङ्कृवाहिकं श्री पुरुषञ्जगत शिवेन वचसात् ऋषाच्छावदांशी यथानः शिवं जगदेव शिवनासतद्रवो युक्ता प्रथमम् यज्ञोपककाञ्च सर्वाञ्जमय सर्वाक्षाद्दान् प्रातः भगवपयजन्दनमो प्रतिनो विशल्यो बाणवावतानिशनस्य अवश्यभ्योपककाञ्च सर्वाञ्जमय सर्वाक्षाद्दान्यो दराधि आश्वासोदिस्ताम्रो अन्तर्भुष्मङ्गलः जयचेन कुमुदा सन्तस्ते यशवेथिवाङ्गेताङ्गमाहिं श्री पुरुषञ्जगत विनमितसात्वागिरिसाक्षावदांशी यथानः स्मनास्तब्धक्षुतार्थमो यज्ञोपककाञ्च सर्वाञ्जमय सर्वाक्षाद्दान्यो दराधि
আমি